सर्वेभ्यः स्वागतम्। अद्य अस्माकं यः कार्यक्रमः अस्ति तस्य नाम अस्ति कार्यकर्ता मेलनं। कार्यकर्ता मेलनं। वयं सर्वे एव कार्यकर्तारः संस्कृतभारत्याः। वयं सर्वेषु केचन पठन्ति, केचन पाठयन्ति, केचन अन्य किमपि संघटनात्मक कार्यं कुर्वन्ति। यथा प्रचारार्थं पत्रकवितरणादि कार्यं कुर्वन्ति। यदि समाजं गच्छामः तर्हि समाजं प्रति संस्कृतस्य विषये श्रद्धया वदन्ति, तदपि संस्कृतविषयकं कार्यमेव। एकः श्लोकः अस्ति, अधिष्ठानं तथा कर्ता करणं च पृथक्विधं, विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम्। तर्हि कस्यापि कार्यस्य कृते एते पञ्चतत्त्वानि सन्ति, तेषां किञ्चित् महत्त्वम् अस्ति। प्रथमम् अस्ति अधिष्ठानम्। अस्माकं कार्यस्य अधिष्ठानम् अस्ति संस्कृतभारतीमध्ये संस्कृतस्य प्रचारः प्रसारः। तर्हि अधिष्ठानं तु दृढम् अस्ति, तस्य विषये अस्माकं सर्वेषां स्पष्टता अस्ति। द्वितीयम् अस्ति कर्ता। तर्हि कार्यं कर्तुं यत् कार्यं नियोजितम् अस्ति तत् कर्तुं के कार्यं कुर्वन्ति, तर्हि वयमेव सर्वे कर्तारः। तर्हि कर्तारः वयमेव। तृतीयमस्ति करणं। करणं नाम साधनं। संस्कृतभारत्याः संस्कृतस्य प्रचारस्य प्रसारस्य तस्य समाजं प्रति नेतव्यमस्ति। तस्य कार्यस्य कृते करणं नाम साधनानि कानि सन्ति, तर्हि यत् किमपि अस्माकं विभागाः सन्ति, आयामाः सन्ति, शैक्षिकायामाः, यथा देववाणी प्रकल्पः अस्ति। देववाणी इति एकं साधनम् अस्ति, तेन वयं संस्कृतं विद्यालयं प्रति नयामः। बालकेन्द्रम् इति साधनम् अस्ति, तेन वयम् अस्माकं संस्कृतं बालानां नाम लघुबालाः सन्ति तेभ्यः नयामः। तृतीयमस्ति पत्रद्वारा संस्कृतम् अस्ति। गृहम् उपवेश्य संस्कृतं पठामः। गीताकेन्द्रम् अस्ति, संस्कृतमाध्यमेन गीतां पठामः, गीतामाध्यमेन संस्कृतं पठामः। बहूनि साधनानि तु सन्ति एव संस्कृतस्य प्रचाराय प्रसाराय। इदानीं करणम् अस्ति, साधनानि सन्ति, कर्तारः सन्ति, अधिष्ठानं दृढमस्ति, परन्तु यावत् वयं साक्षात् क्रियां न कुर्मः तावत् एतस्य कस्यापि उपयोगः नास्ति। अतः अग्रिमः अस्ति चेष्टा। चेष्टा नाम साक्षात् क्रिया। तर्हि क्रियां तु वयं कुर्मः, यथा उक्तं नाम संस्कृतस्य विषये श्रद्धया समाजं प्रति गच्छामः, संस्कृतस्य सर्वत्र व्याप्ति भवतु, संस्कृतस्य स्तरवर्धनं भवतु इत्यर्थं स्वस्यापि स्तरवर्धनं भवतु इत्यर्थं पठामः, अन्येभ्यः अपि पाठयामः, यत्र कुत्रापि गच्छामः जनान् प्रेरयामः, संस्कृतं कियद् उपयुक्तम् अस्ति इति वदामः। तर्हि एतदपि वयं कुर्मः एव, क्रिया अपि कुर्मः। पुनः संस्कृतभाषा का अस्ति? देवभाषा। सत्यं किल? देवभाषा संस्कृतभाषा, तस्याः यदि वयं कार्यं कुर्मः, संस्कृतभाषया कृते कार्यं कुर्मः, देवभाषया कृते नाम साक्षात् देवस्य कार्यमेव कुर्मः, तर्हि यत् पञ्चमं तत्त्वम् अस्ति दैवं, तत्तु अस्माकं कृते अनुकूलं भवति एव। दैवकार्यस्य कृते दैवम् अननुकूलं कथं, तर्हि तदपि भवति एव। तर्हि एतत् सर्वं स्वीकृत्य वयं यदा कार्ये भवामः, कार्यं कुर्मः, तदा अहम् एकाकी नास्मि, मया सह मत्सदृशाः इतोपि केचन जनाः सन्ति, ये संस्कृतस्य कृते बहु श्रद्धया निष्ठया कार्यं कुर्वन्ति। तादृशः जनाः मां परितः निवसन्ति। एतद् अस्माकं ज्ञानं कदा भवति? यदि वयं तादृशं विचारं कुर्वन्तः जनाः के, ये संस्कृतस्य व्याप्ति भवतु, संस्कृतस्य प्रचारः भवतु, संस्कृतस्य शिक्षणं भवतु, संस्कृतं संस्कृतेन पाठयामः, एतादृशः विचारः कुर्वन्ति, तादृशः समविचारिणः जनाः अस्माकं परितः अपि सन्ति इति यदा अस्माकं ज्ञानं भवति, तेन किं भवति? अस्माकं कार्यस्य ऊर्जा अपि वर्धिता भवति। वयं स्वयं प्रेरणां प्राप्नुमः। वयं यदा संस्कृतकार्यं कुर्मः, संस्कृतभारत्याः एका रीतिः अस्ति, नाम सङ्घटनस्य कार्यं कथमस्ति? काश्चित् एका रीतिः अस्ति, रीतिम् अनुसृत्य वयं कार्यं कुर्मः, स्वस्य कौशल्यं तत्र योजयामः। तत् कौशल्यं योजयित्वा कार्यं कथम् उत्तमं भवेत् तत् पश्यामः। परन्तु मम एव कौशलं तत्र भवति, तेन तादृशं बृहत् कार्यमहं साधयितुं न शक्नोमि। यदि मम कौशलं तथा अन्यस्य कस्यापि कौशलं इतोपि कस्यचित्
कौशलम् एतत् सर्वम् एकत्रितम् आगच्छति तर्हि वयं बहु दीर्घं लक्ष्यं प्राप्तुं शक्नुमः। तर्हि तदर्थम् एतद् आवश्यकमस्ति। मां परितः कति जनाः एतत् कार्यं कुर्वन्ति, संस्कृतकार्यं कुर्वन्ति, तादृशाणां मम परिचयः आवश्यकः। तादृशः परिचयः गृहम् उपविश्यतु न भवति, तर्हि एतादृशेषु मेलनेषु एव तादृशः परिचयः भवितुम् अर्हति। तर्हि परिचयं प्राप्तुम् एतदेकं कार्यकर्ता मेलनं भवतु। एतादृशम् एकस्मिन् मेलने एव सर्वं साधितं भवति इति नास्ति। वारं वारं मिलामः चेत् इतोपि अस्माकं सम्बन्धाः दृढाः भविष्यन्ति, परन्तु कुत्रचित् आरम्भः तु आवश्यकः। तर्हि एतस्य मेलनस्य आरम्भः इत्येव प्रयोजनमस्ति। इदानीं वयं अस्मिन् मेलने बहुषु सत्रेषु वयं परस्परं जानीमः। तादृशी सत्ररचना कृता अस्ति। अस्माकं कार्यगणः इदानीम् अस्य मेलनस्य कार्यगणः अस्ति, सः सत्राणां चालनं करिष्यन्ति। तत्र मनसा सहभागं कुर्मः, वयं मिलामः, अन्येभ्यः इतः ऊर्जां सम्प्राप्य समाजं गच्छामः। तत्र गत्वा अस्माकं संस्कृतस्य विषये तु वयं वदामः, परन्तु संस्कृतभारत्याः विषये अपि वदामः। तद्विषये कथं कार्यं शक्यमस्ति एतस्य अस्माकं चिन्तनं भवतु, अन्ये अपि अत्र युक्ताः भवन्तु, तदर्थमपि वयं कार्यं कुर्मः। तर्हि कार्यकर्ता मेलनस्य प्रास्ताविकं नाम प्रयोजनं किमस्ति इति प्रायः सर्वे ज्ञातवन्तः। तर्हि अत्र एव साधयामि। धन्यवादः।